पूजार्थं क्षीरं निवेदयामि। ओम प्राणाय स्वाहा, ओम अपानाय स्वाहा, ओम ज्ञानाय स्वाहा, ओम उदानाय स्वाहा, ओम समानाय स्वाहा। मध्ये मध्ये पानीयं समर्पयामि। अमृतापितानमस्य हस्तौ प्रक्षालयामि, पादौ प्रक्षालयामि, शुद्धाचमनीयं समर्पयामि। ताम्बूलं भोजे फलेश्च मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगुह्यतां। ताम्बूलं समर्पयामि। ताम्बूलचमनानन्तरं शुद्धाचमनीयं समर्पयामि। अघोरेभ्यति नीराजनम्। ओम दुर्गां देवीं शरणमहं प्रपद्ये सुकराशतरसे नमः। अग्ने त्वं मार्गाभ्यो अस्मान् स्वस्तिर्दुर्गां हित्वा तोष्यं पृथ्वी बहुलानमुर्वी भवा लोकाय नर्याश्योः विश्वानि नो दुर्गः जातवेदस्य धर्मनामादविदातिवर्षि अग्ने त्रिवन्मनसा घृणामास्मान् भवत्यविदातमूनाः उदनाजितकं सहमानमग्रवग्रिकं वयं परमास्पदस्ताः।